श्रीशुक्रस्तवराजः स्तोत्रम्। ॐ अस्य श्री शुक्रस्तवराजस्य प्रजापतिऋषिः अनुष्टुप् छन्दः शुक्रो देवता श्रीशुक्रप्रीत्यर्थे पाठे विनियोगः। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजिता वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः। अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितफलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो भवेत् राज्यं स्त्रीकामः श्रियमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूज्येत् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा। प्रातःकाले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजिता वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः। अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितफलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं। राज्यकामो भवेत् राज्यं स्त्रीकामः श्रियमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते
अन्यवारे तु होरायां पूज्येद्भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्ततत्प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजित वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितफलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेत् राज्यं स्त्रीकामः स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूज्येद्भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्ततत्प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजित वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितफलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेत् राज्यं
स्त्रीकामः स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूज्येत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजिता वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितः फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेत् राज्यं स्त्रीकामः स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूज्येत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजिता वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितः फलं पुत्रकामो लभेत् पुत्रान्
श्रीकामो लभते श्रियं राज्यकामो भवेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूज्येत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजिता वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि लभते वाञ्छितः फलं पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियं राज्यकामो भवेद्राज्यं स्त्रीकामः स्त्रियमुत्तमां भृगुवारे प्रयत्नेन पठितव्यं समाहिते अन्यवारे तु होरायां पूज्येत् भृगुनन्दनं रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात् यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ दैत्यदानवपूजिता वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग परेण तपसा शुद्धः शङ्करो लोकसुन्दरः प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः नमः शुक्राय काव्याय भृगुपुत्राय धीमहि नमः कारणरूपाय नमस्ते कारणात्मने स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः यः पठेत् शृणुयाद्वापि
लभते वाञ्छितफलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभते श्रियम्। राज्यकामो भवेद् राज्यम्, स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते, अन्यवारे तु होरायां पूज्येत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः, सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ, दैत्यदानवपूजिता, वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग, परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः, यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः। अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्, विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता, जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः, यः पठेत् शृणुयाद्वापि लभते वाञ्छितफलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभते श्रियम्। राज्यकामो भवेद् राज्यम्, स्त्रीकामः श्रियमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते, अन्यवारे तु होरायां पूज्येत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः, सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ, दैत्यदानवपूजिता, वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग, परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः, यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः। अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान्, विद्यया जीवयच्छुक्रो नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता, जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं
भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितः फलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभते श्रियम्। राज्यकामो भवेत् राज्यं, स्त्रीकामः श्रियमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूज्येत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। ॐ नमस्ते भार्गवः श्रेष्ठ, दैत्यदानवपूजिता। वृष्टिरोधप्रकर्ते च वृष्टिकर्ते नमो नमः। देवयानी पितस्तुभ्यं वेदवेदाङ्गपारग। परेण तपसा शुद्धः शङ्करो लोकसुन्दरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे। तारामण्डलमध्यस्थ स्वभासा भासिताम्बरः। यस्योदये जगत्सर्वं मङ्गलाहं भवेद्यः। अस्तं यास्ते ह्यरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्यया जीवयच्छुक्रो। नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराजप्रदो जीवस्तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वगीर्वाणवन्दिता। जीवपुत्राय यो विद्यां प्रादा तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तवराजमिमं पुण्यं भार्गवस्य महात्मनः। यः पठेत् शृणुयाद्वापि लभते वाञ्छितः फलम्। पुत्रकामो लभेत् पुत्रान्, श्रीकामो लभते श्रियम्। राज्यकामो भवेत् राज्यं, स्त्रीकामः श्रियमुत्तमम्। भृगुवारे प्रयत्नेन पठितव्यं समाहिते। अन्यवारे तु होरायां पूज्येत् भृगुनन्दनम्। रोगार्तो मुच्यते रोगात्, भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते जन्तुस्ततत् प्राप्नोति सर्वदा। प्रातः काले प्रकर्तव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिम्। श्री ब्रह्मयामले शुक्रस्तवराजस्तोत्रम्। श्री शुक्रार्पणमस्तु। ओम श्री शुक्राय नमः।